तन्त्रोक्तश्रीलक्ष्मीकवचम्। ॐ अस्य श्रीलक्ष्मी कवचस्तोत्रस्य श्रीश्वरो देवता। अनुष्टुप् छन्दः श्रीलक्ष्मी प्रीत्यर्थे पाठे विनियोगः। ॐ लक्ष्मी मे चाग्रतः पातु कमला पातु पृष्ठतः नारायणी शीर्षदेशे सर्वांगे श्रीस्वरूपिणी रामपत्नी तु प्रत्यंगे सदावत्तु शमेश्वरी। विशालाक्षी योगमाया कौमारी चक्रिणी तथा जयदात्री धनदात्री पाशाक्षमालिनी शुभा। हरिप्रिया हरिरामा जयंकरी महोदरी कृष्णपरायणा देवी श्रीकृष्ण मनमोहिनी। जयंकरी महारौद्री सिद्धिदात्री शुभंकरी सुखदा मोक्षदा देवी चित्रकूट निवासिनी। भयं हरतु भक्तानां भवबन्धं विमुच्यतु। कवचं तन्महापुण्यं यः पठेत् भक्तिसंयुतः त्रिसन्ध्यमेकसन्ध्यं वा मुच्यते सर्वसङ्कटात्। एतत् कवचस्य पठनं धनपुत्रविवर्धनं भीतिर्विनाशनं चैव त्रिषु लोकेषु कीर्तितं। भूर्जपत्रे समालिख्य रोचना कुङ्कुमेन तु धारणाद्गलदेशे च सर्वसिद्धिर्भविष्यति। अपुत्रो लभते पुत्र धनार्थी लभते धनं मोक्षार्थी मोक्षमाप्नोति कवचस्य प्रसादतः। गर्भिणी लभते पुत्रं वन्ध्या च गर्भिणी भवेत्। धारयेद्यपि कण्ठे च अथवा वामबाहुके यः पठेन्नियतं भक्त्या स एव विष्णुवद् भवेत्। मृत्युव्याधिभयं तस्य नास्ति किञ्चिन्महीतले। पठेद्वा पाठयेद्वापि शृणुयात् श्रावयेद्यदि सर्वपापविमुक्तस्तु लभते परमां गतिम्। संकटे विपदे घोरे तथा च गहने वने राजद्वारे च नौकायां तथा चरणमध्यतः। पठनाद्धारणादस्य जयमाप्नोति निश्चितम्। अपुत्रा च तथा वन्ध्या त्रिपक्षं शृणुयाद्यदि सुपुत्रं लभते सा तु दीर्घायुष्कं यशस्विनं। शृणुयाद्य शुद्धबुद्ध्या त्वमासौ विप्रवक्त्रतः सर्वान् कामानवाप्नोति सर्वबन्धाद्विमुच्यते। मृतवत्सा जीववत्सा त्रिमासं श्रवणं यदि रोगी रोगाद्विमुच्येत पठनान्मासां लिखित्वा भूर्जपत्रे च अथवा ताडपत्रके स्थापयन्नियतं गेहेनाग्निचौरभयं क्वचित्। शृणुयाद्धारयेद्वापि पठेद्वा पाठयेदपि। यः पुमान् सततं तस्मिन् प्रसन्ना सर्वदेवता। बहुना किमिहोक्तेन सर्वजीवेश्वरेश्वरी। आद्याशक्तिर्महालक्ष्मीर्भक्तानुग्रहकारिणी। धारके पाठके चैव निश्चला निवसेद् ध्रुवम्। इति तन्त्रोक्तं लक्ष्मीकवचं सम्पूर्णम्।